अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। वर्णिमेषरमणीयदर्शनं मन्दहासरुचिराननाम्बुजं पूजितं सुरनरोत्तमैर्मुदा धर्मनन्दनमहं विचिन्तये। ईशावास्योपनिषदि तृतीयः मन्त्रः। असुरिया नाम ते लोका। असुरिया नाम ते लोका अंधेन तमसा वृताः तागस्ते प्रेत्याभिगच्छन्ति एके च आत्महनो जनाः। तदादौ अस्य मन्त्रस्य भाष्यस्य च पारायणम्। विद्यायाम् अविलम्बेन प्रवर्तये अविदुषाम् अनर्थमाः असुरिया नाम इति। असुरिया नाम ते लोका अन्धेन तमसा वृताः तागस्ते प्रेत्याभिगच्छन्ति एके चात्महनो जनाः। असुराः तमः प्रकृतयः तेषाम् उपभोगार्थाः असुर्याः नामेति प्रसिद्धौ। अतिभीषणत्वेन प्रसिद्धाः अन्धेन तमसा वृताः गाढान्धकार आविष्टाः लोकाः सन्ति इति शेषः। ते प्रेत्य मृत्वा तान् लोकान् अभिगच्छन्ति प्राप्नुवन्ति एके च आत्महनः। आत्महनः ब्रह्मज्ञानविधुराः। ब्रह्मज्ञानविधुराः हि आत्मानम् अवसादयन्ति संसारकान्तारे। ततो ज्ञानविधुराः आत्महनः उच्यन्ते। असन्ने वसभवति असद्ब्रह्मेति वेधचेत् इति श्रुतेश्च। ननु ब्रह्मज्ञानवैधुर्ये मा भूदपवर्गः स्यात्तु सुकृतसाध्यो लोकः तत्कथमुच्यते नरकान् प्राप्नुवन्तीति। तत्राह जनाः इति। आत्महनो हि जनाः जनिमन्तः यदा कदाचित् ईषणावेगेन ज्ञानानुष्ठानवैकल्यसम्भवेन नरकान् अभिगच्छन्ति इति यावत्। यथा मन्दाकिन्या अपि वियत्तलात् प्रच्युतायाः स्वाभाव्यात् अवर्जनीयः क्षारसागरसमावेशः क्रमशः तद्वदेव आत्मज्ञानविधुराणाम् ईषणावेगयोगेन ज्ञानानुष्ठानादि वैपरीत्यसम्भवेन अवर्जनीयो निरयपातः इति भावः। यद्वा लोक्यन्ते अनुभूयन्ते इति लोकाः कर्मफलरूपा योनयः ते च असुर्याः आत्मज्ञानविधुराः एव असुराः तेषामुपभोग्याः। यस्मिन् तमसि नात्मापि लक्ष्यते तदन्धं तमः तच्च आत्मस्वरूपाज्ञानं देवोऽहं मनुष्योऽहम् इति विपरीतज्ञानं तेन आविष्टाश्च तादृशानि नानाविधजन्मानि अभिगच्छन्ति इति। प्रथममन्त्रे
परमपुरुषस्य सर्वव्यापकत्वं वासुदेवार्थ-शब्दार्थः अपि चिन्तितः। द्वितीये मंत्रे कुर्वन्नेवेह कर्माणि इति यावज्जीवन्तु कर्मादिकमपि अनुष्ठेयमेव तदपि फलाभिसन्धिरहितम् मुमुक्षुभिः अपि इत्युक्तत्वात् मोक्षकारणत्वेनापि नित्यनैमित्तिकप्रायश्चित्तादिकं निखिलमपि आश्रमोचितं वर्णोचितं दायित्वोचितं परंपरायां समागतं च निखिलमपि कर्म अनुष्ठेयमेव तद्विना मार्गान्तरं नास्ति इत्यभिहितम्। किंच एतस्मिन् मुमुक्षुमार्गे भगवदुपासनमार्गे उपासनामार्गे समेषां सर्वेषां महता वेगेन शीघ्रमेव प्रवेशः भवेत्। तत्र विलम्बः मा भवेत्। विलम्बो भवति चेत् पुनर्जन्मान्तरं कीदृशम् अवाप्य वयम् एतस्मिन् मार्गे पुनरप्यागच्छामः इति तु न ज्ञायते एव। अतः अवाप्तं जन्म अवाप्तं ज्ञानं सार्थकं कर्तव्यं, प्रयोजनवद् भवेत्। व्यर्थाय जन्म न गच्छेत्। अतः एतस्मिन् परमपुरुष आराधने अविलम्बेनैव अस्माकं सर्वेषां प्रवेशः भवेत्, प्रवृत्तिर्भवेत्। यदि वयम् एतस्मिन्नपि जन्मनि परमपुरुषं न विन्दामहे न हि अनुविद्य विजानीय प्रवृत्ताः न भवामः तर्हि अंधं तमः प्रवेशः एव निरयपातः एव। अतः स्पष्टयन्ति ये परम् अविद्वांसः भवन्ति, न विन्दन्ति, न जानन्ति, परमपुरुषं न उपासनेन सन्तुष्टं कुर्वन्ति, न कुर्वन्ति, तर्हि ते निरयमेव प्राप्नुवन्ति, नरकमेव प्राप्नुवन्ति। अविदुषाम् अनर्थमाह इदं जन्म व्यर्थाय कल्पते। व्यर्थाय कल्पते इत्येतदेव न, अनर्थप्राप्तिः अपि भवति, नरकप्राप्तिः अपि भवति। पुनर्जन्म जन्मान्तरादिकमपि कियज्जन्म अनन्तरं वा पुनरपि एतादृशमार्गे समायान्ति इत्यपि वक्तुमपि न शक्यते। अतः अस्माभिर्जाग्रतैर्भाव्यम्। ये परम् अंधेन तमसा वृताः, गाढान्धकारतमः, तादृशाः लोकाः, निरयलोकाः, नरकलोकाः तान् प्राप्नुवन्ति। के ये के च आत्महनो जनाः, आत्मघातिनः जनाः, आत्मानं हन्ति इति आत्मघाती, आत्मानं व्यर्थं करोति। वस्तुतः आत्मा तो स एव परमपुरुषः, तं न जानाति, न उपासते, अतः स्वयम् आत्मघाती। आत्मघाती इति शब्दस्य तु लोके आत्महत्या इत्येवं रूपेण वर्तते।
एतस्य पाञ्चभौतिकस्य शरीरस्य हानिः इति दृष्ट्या उच्यते। एवं नास्ति औपनिषद् मार्गे। आत्मघातः इति चेत् आत्मनः एव नाशः। आत्मनः नाशः कथं भवति? आत्मा इत्येवं रूपेण विद्यमानः यः परमात्मा तस्य ज्ञानं न भवति चेत्, तं न जानाति चेत्, तं न उपासते चेत्, तम् उपास्य न प्राप्नोति चेत् आत्मघातः। आत्महनः जनाः ये के च वर्तन्ते ते अंधेन तपसा वृताः ये लोकाः वर्तन्ते, निर्यलोकाः वर्तन्ते, तानेव प्राप्नुवन्ति। इतः प्रेत्य अभिगच्छन्ति, अभीतः तमेव लोकं प्राप्नुवन्ति। यदि आत्मघातिनो भवन्ति तर्हि, यदि आत्मानं परमात्मानं अनुपास्य तम अविज्ञाय तम अनवाप्य ये परम मुक्ताः न भवन्ति, स्वकीयं जन्म केवलं रूपरसगन्धस्पर्शादि विषयभोगे एव प्रच्यवन्ति। तत्तादृशाः जनाः लोकाः, लोकस्थाः जनाः, सामान्याः लौकिकाः केवलं पाञ्चभौतिकदेहस्य सुखादिकमेव इच्छन्तः ते निरयं प्राप्नुवन्ति। असुर्या नाम ते लोकाः, तेषां कृते आसुरः लोकः नाम निरयलोकः, नरकलोकः। असुराणां राक्षसानां कृते एव अयम् असुरस्य इदम् इत्येवं रूपेण यत् प्रसिद्धम् आसुर्यं लोकम्, आसुर्यः लोकः, तानेव लोकान् ते इतः प्रेत्य अभिगच्छन्ति। अतः प्राप्तं जन्म सार्थकं कुर्वन् झटित्येव परमपुरुषोपासने, भगवदुपासने, भगवदाराधने, भगवदुक्तक्रमेणैव जीवनयापने स्वां शीघ्रं नियोजयेत्। त्वरया वेगेन, विलम्बः न कार्यः। अतः एतादृशं जाग्रद्वचनम् आदावेव उपदिशति। तत्र भाष्यं सुबोधिनी भाष्यं गोपालानन्दस्वामिनः अनुगृह्णन्ति। योगिराट् असुराः तमः प्रकृतयः तेषाम् उपभोग असुराः के सुरभिन्नाः राक्षसाः, तेषां प्रकृतिः का? तमः प्रकृतयः असुराः राक्षसाः, तेषाम् उपभोगार्थमेव विद्यमानाः लोकाः के चेत् आसुरलोकः, नरकलोकः, निरयलोकः। ते एव लोका असुर्या नाम इति प्रसिद्धौ। ये अंधेन तमसा वृताः आत्मघातिनः वर्तन्ते तेषां कृते आसुरलोकः एव खलु, तदेव खलु तेषां कृते। नाम सः लोकः तेषां कृते एव इति प्रसिद्धः, स्पष्टः, निश्चितः। तद्विषये पुनः अस्माभिः परिचायनीयम्, उपपादनीयं न भवति। इसलिए असुर्या नाम इति प्रसिद्धौ, पश्यति नामेति प्रसिद्धौ। असुर्या नामाः के नाम लोकाः के ते लोकाः? आसुरप्रकृतीनां कृते एव विद्यमानाः लोकाः, ते अतिभीषणत्वेन रूपेण प्रसिद्धाः।
नरकलोकस्य भीषणलोकस्य प्रसिद्धिः कथं भवति? उपपाद्यते खलु तत्र वचनामृते अपि आगच्छति खलु। कुत्र आगच्छति? नरकलोकस्य उपवर्णनादिकम् आगच्छति खलु तत्र वचनामृते आगच्छति अथवा अन्यत्र एकः ग्रन्थः अस्ति खलु पृथक् न नरकलोकनो उपवर्णन आवे छे ना आने उनको ऐसा तेल में यमदंडः निष्कुलानंद स्वामिभिः विरचित ग्रन्थः यमदण्डग्रन्थः। तेषां कृते कीदृशदण्डादिकं भवति आसुरप्रकृतीनां तामसानां कृते इति तत्र उपवर्णितं खलु। उपवर्णितरीत्या प्रसिद्धः अयं लोकः अतिभीषणत्वेन प्राणहानिः न भवति, परन्तु तत्र तैले यथा अत्र किमस्ति पिष्टादिकं पक्वं भवति, आटा इत्यादिकं तैले पक्वं भवति, तथा एषः पक्वो भवति। तत्र ज्वलमान अग्निमध्ये तैलं तत् तैलमध्ये एनं पातयन्ति, क्वथन् भवति, हिंसामनुभवति, प्राणवियोगस्तु न भवति। अत्र तु वयं कदाचित् तादृशे पतामः, प्राणवियोगोऽपि भवति किञ्चित् काले एव, तत्र प्राणवियोगो न भवति, परन्तु तत्तादृशां वेदनाविशेषं ते अस्मत्कृते यच्छन्ति येन पुनरपि तादृशम् अपराध्यादिकं कर्तुमेव प्रयत्नरताः न भवेम। तादृशस्वभावः एव अस्मत्तः अपगच्छेत्। तत्तादृशरूपेण भीषणरूपेण अतिभीषणरूपेण प्रसिद्धः तल्लोकः पूर्णरूपेण गाढान्धतमसा आवृतः। तत्र अन्धकारः एव। पापलोकः चेत् किं भवति? तत्र अन्धकारः एव खलु भवति। अन्धेन तमसावृताः गाढान्धकारविशिष्टाः ते लोकाः निरीयलोकाः नरकलोकाः ते प्रेत्याभिगच्छन्ति, तान् लोकान् अभिगच्छन्ति प्राप्नुवन्ति। इतः प्रकर्षेण यदा शरीरं परित्यज्य निर्गच्छन्ति तदानीं एते आत्मघातिनः जनाः स्वात्मानं व्यर्थाय प्रायोजयन् खलु। अतः आत्मघातिनः इमे जनाः तल्लोकं प्राप्नुवन्ति। ते केते आत्महनः आत्मघातिनः आत्मानं हिनस्ति नाशयति। नाम यः आत्मा इत्येवं रूपेण विद्यमानः परमात्मा वर्तते, आपलव्याप्तौ सर्वत्रापि व्याप्य विद्यमानः परमपुरुषः परं ब्रह्म, तं न जानन्ति। अतः आत्महनः इमे तं न उपासन्ते, अतः इमे आत्महनः जनाः ब्रह्मज्ञानविधुराः, ब्रह्मज्ञानरहिताः इत्यर्थः। ब्रह्मज्ञानविधुराः हि आत्मानम् अवसादयन्ति नाशयन्ति। परमपुरुषज्ञानाभावात् स्वापेक्षया अत्यन्तम् उत्कृष्टस्य परमपुरुषस्य पुरुषोत्तमस्य अखिलहेयप्रत्यनीकस्य कल्याणगुणैकतानस्य सर्वकारणकारणस्य परमात्मनः ज्ञानाभावात् आत्मानम् अवसादयन्ति, अपने को ही नाश कर देते हैं। ततो ब्रह्मज्ञानविधुराः आत्मना अतएव ब्रह्मज्ञानविधुराः एव आत्महनः इत्येवं रूपेण उच्यन्ते। ते आत्महनः जनाः आत्मघातिनः जनाः ब्रह्मज्ञानविधुराः जनाः असुरीलोकान् खलु आसुरीलोकान् खलु प्राप्नुवन्ति। आसुरलोकः यदि न प्राप्तव्यः तर्हि महता वेगेन परमपुरुषज्ञानविषये उपासने प्रवृत्ताः भवेयुः।
ये कैसे आप बोलते हैं? आत्मा नास्ति इत्येवं रूपेण यः वदन् उपपादयन् तस्मिन्नेव मार्गे गच्छति, सः नास्ति इत्येवं रूपेण संपूर्णरूपेण अभिज्ञाय केवलम् इदं पाञ्चभौतिकशरीरमेव अहम् इत्येवं रूपेण मत्वा एतत् सुखभोगादि विषये एव प्रवृत्तः यदा भवति, तदानीं सः स्वतः अपि असत्कल्पो भवति। जो परम ब्रह्म असत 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 वो नहीं है, वो नहीं है, हम ही है, हम ही है, हम ही है, ऐसा बोलते बोलते अपने का ही सुख लालसा में पूर्ण रूप में डूबे होते हैं। वो स्वयं असन हो जाएगा, नहीं रहने वाला हो जाएगा। हम देखे भी है, जितना सुख भोग लालसा में ज़्यादा पड़ते हैं उतना जल्दी वो यहाँ से चला गया होता है, दिखते ही नहीं। ये परम ब्रह्मज्ञानिनः परमपुरुष उपासकाः तन्मार्गे विद्यमानाः साधवः मुमुक्षवः त्यागिनः ते तु बहुकालं चिरकालं परमपुरुषमुपास्य यावता तस्य प्राप्तिर्न भवति तावत्कालम् उपासनं कृत्वा इतः इमं लोकं परित्यज्य साक्षात् तमेव प्राप्नुवन्ति। अतः एते सर्वेपि दीर्घकालं भवन्ति, उपासकाः, साधवः, मुमुक्षवः, ब्रह्मचारिणः। यतोहि विषयभोगलालसा नहीं है, केवलं परमपुरुष उपासनं, योगः, नित्यव्यायामः, अनुसन्धानं, समये समये एव यावदुपादेयं तावदेव आहारादिकं केवलं शरीरमात्रपरिरक्षणार्थमेव स्वीकुर्वन्ति, न भोगिनः। अतः यावत् दीर्घकालं निवस्य अस्मिन् लोके परमपुरुषस्य उपासनं कर्तुं शक्नुवन्ति तावत्कालम् उषित्वा कृत्वा इतः गच्छन्ति। अतः दीर्घकालजीविनः, चिरजीविनः, बहुकालजीविनः। उपभोगिनः तु शीघ्रम् इतः निर्गच्छन्ति, व्याध्यादिना पीडिताः भवन्ति, भोगलालसया अतिभोगादिना च स्वीयं जीवनं व्यर्थं कुर्वन्ति। प्राप्तम् इदं पाञ्चभौतिकं देहमपि धर्माय न कल्पयन्ति, अपि तु अधर्माय कल्पयन्ति। अतः स्पष्टयति जो भगवान नहीं है, नहीं है, नहीं है ऐसा बोलते बोलते वो अपना ही केवल शरीर भोग में रह जाता है, वो स्वयं असन्न हो जाएगा, नहीं रहने वाला हो जाएगा। असन्नेव स भवति असत् ब्रह्मेति वेद चेत् ब्रह्म असत् असत् इति यः वेद सः स्वतः एव असन् भवति, असन्नेव भवति। अतः तद्ब्रह्म वर्तते, तदुपास्यं, तदर्थम् इदं जन्म इत्येवं रूपेण विज्ञाय शीघ्रं ब्रह्मोपासने त्वरया प्रवेशः भवेत्। विलम्बः मा कारुषीः, कोई भी कारण से विलम्ब नहीं करो। अच्छा भैया, ब्रह्मज्ञान नहीं है तो यहाँ जो नित्य नैमित्तिक प्रायश्चित तारीख बोला है वो करते करते तो वो स्वर्ग तो प्राप्त कर लेगा। उनके लिए क्यों नहीं है ऐसा बोलते हैं, प्रश्न तो आएगा। आत्महनः चेत् ब्रह्मज्ञान विधुराः इत्युक्तम्। ब्रह्मज्ञान नहीं है उनको, ब्रह्म अस्ति इति नाङ्गीकरोति, परन्तु सः पूर्वकाण्डोदितं यज्ञयागाद्यनुष्ठानादिकं सर्वमपि करोति, तदनुगुणं च स्वर्गं प्राप्नोति। आप
तो बोलते नरक प्राप्ति ही थी, ये कथई कैसे? ऐसे तो प्रश्न आएगा ही, इसलिए वो आक्षेप करते हैं। ननु ब्रह्मज्ञान वैधुर्ये मा भूत अपवर्गः, ब्रह्मज्ञान नहीं ना, अपवर्गो मास्तु मोक्षो मास्तु, परंतु यज्ञयागाद्यनुष्ठानादिकं कृतम्, अग्निष्टोमादिकं कृतम्, अग्निष्टोमेन स्वर्गकामो यजेत, स्वर्ग प्राप्ति होगा, परम सुख है, तो क्यों आप निरय प्राप्ति ऐसा बोलते हैं? क्या देखो, भूत मा भूत अपवर्गः स्यात् तो सुकृत साध्यो लोकः, अच्छा काम किया तो अच्छा लोक प्राप्ति तो होगा। अच्छा लोक क्या है? स्वर्गलोक है, इंद्रलोक है। तत् कथमुच्यते नरकान् प्राप्नुवन्ति इति, जो ब्रह्मज्ञान विधुराः आत्मघातिनः ते नरकं प्राप्नुवन्ति इति कथमुच्यते? तत्राह जनाः इति। आत्महनो जनाः, आत्महनो ही जनाः, जनाः जनिमन्तः, जिसको जन्म है वो जन है, जन्म के आधार से अपना शरीर इत्यादि का सुख भोग में तो लग ही जाता है। यदा कदाचित ईषणावेगेन, इच्छा जनिमान आ गया तो उसको तो इच्छा तो ऐसा आ जाता है, इच्छा का वेग भी आ जाता है। ईषणायाः आवेगः, यदा कदाचित ईषणा आवेगेन ज्ञानानुष्ठान वैकल्य संभवेन, या ये तो लोक है, जन है, जनिमान है, उत्पत्तिमान है, ये प्रकृति लोक में जन्म लिया है। प्रकृति लोक में आ गया तो प्रकृति का इतना आवेग आता है ना, बोलते ना गांव में तो थोड़ा सात्विक लोग होते हैं। आ तो अमदावादी छे, आमा क्या रे क्या नो सात्विक आवे एम, क्यों? प्रकृति संबंधः अधिकः अत्र, लोक संबंधः विषय आवेगः अधिकः। लोके ईषण आवेगेन यदा कदाचित् विकलता तु भवत्येव, भवति चेत् नरकं निश्चितमेव। करोति कर्मादिकं कृत्वापि कुत्र गच्छति? स्वर्गं गच्छति, गत्वा क्षीणे पुण्ये मर्त्यलोकं विशति, अत्रागत्य पुनः जनिमान्, तस्मिन् जन्मनि नाभूत् आगामि जन्मनि भवेत् ईषणावेगः, ततोप्यागामि जन्मनि भवेत्। अत्रैव अस्ति इति चेत् ईषणा आवेगः अद्य न श्वः, श्वः न परश्वः, एतज्जन्म न आगामि जन्म, आगामि जन्म न ततोप्यागामि जन्म। यदा कदापि अस्य ईषणायाः आवेगो भूत्वा एषः पतितः भवत्येव। इसलिए यहाँ से बच के जाना है भाई। इतः कथमपि निर्गन्तव्यं चेत् सः मार्गः यज्ञयागादिमार्गः नास्ति, केवलम् उपासनामार्गः, परमपुरुष आराधनमार्गः। यज्ञयागादिकं नानुष्ठेयमिति न, आराधनरूपेण अनुष्ठेयं, भगवदाराधनरूपेण, भगवदुपासनरूपेण कर्तव्यं। तदानीमेव कर्म से भी छूट जाता है, जन्म से भी छूट जाता है। ये कैसे है उसका उदाहरण देते हैं स्वामी, कितना बहुत जोड़ता है। देखो योगी राठ है, यथा मंदाकिन्या अपि वियत्तलात् प्रच्युतायाः निम्नग
निम्नगा स्वाभाव्यात् अवर्जनीयः क्षारसागरसमावेशः क्रमशः। मंदाकिनी है, गंगा है, तो अभी तो नीचे आ गई, उसका आवेग होता है ना? वियत्तलात् प्रच्युता, वियत नाम आकाश, आकाशात प्रकर्षेण अच्युता, वेग से आ गई। तो आ गई तो क्या वो यहाँ ही रह सकती है क्या? अंत में तो उसको भी कहीं ना कहीं जाके क्षार समुद्र में तो विलय होना, तो समुद्र में हम अभी हो जाते हैं, परंतु क्षार समुद्र क्षीर सागर में तो नहीं जा सकती है वो, वहां से आई तो यदा कदाचित् भवत्येव। अतः जनिमान् पुरुषः एषः यदा कदापि एतस्मिन् विषय आवेगे, ईषणावेगः, तत्र वियत्तलादागत वेगः। पानी कैसे है, ऊपर से गिरता है तो कोई भी चीज नीचे आते आते वेग ज़्यादा होता है ना? इतना वेग से आती है। यहाँ जो भी करेगा, कुछ ऋषि आएगा, वो संध्या करेगा, ये करेगा, तर्पण करेंगे, कितने जन्मों जन्म से आया हुआ उसको भी पूरा पावन करेगा, परंतु अंततो गत्वा प्रविशति क्षीर सागर वा क्षर सागर लवण सागरं प्राप्नोति एवं एषः अपि जन्म जन्मान्तरादिकमपि अवाप्य यदा कदाचित् ईषणावेगेन, इच्छावेगेन, रसवेगेन, विषय आवेगेन प्रच्युतः भवत्येव। इसलिए यहाँ पर जन्म लिया तो जागृत रहना। एकम क्षण गुरुजी। अरे क्षार सागर समावेशः क्रमशः तद्वदेव आत्मज्ञान विधुराणाम ईषणावेगेन, ईषणावेग योगेन, इच्छा है ना, ये विषय इच्छा, वो विषय इच्छा अभी नहीं है, होगा तो थोड़ी देर में स्वामी के बाद आ जाएगा। 5000 रखा तो नहीं होगा, 5 लाख रख दिया तो आ ही जाएगा। ईषणावेग ऐसा है। अतः तदानीं ज्ञानानुष्ठान वैदुर्यम आगच्छति, है ना? ज्ञानानुष्ठानादि वैपरीत्य संभवेन, अनुष्ठान में वैपरीत्य विपरीतता आ जाएगा। संध्या जल्दी करके पहुंच जाएगा वहाँ। 5 लाख का समाचार भाई, क्यों 5000 का नहीं है? विपरीतता आगच्छति, समयं परित्यज्य निर्गच्छति, यज्ञागादिकम् अल्पं कृत्वा गच्छति। हम बोलते हैं ना कभी कभी, आज तो इतना महा मेहमान ऐसा आ रहे हैं, मेहमान आ रहे हैं, यजमान श्री वो भी हो, है ना? इतना ऐश्वर्य देने वाला है ना। अतः जल्दी करो। अतः ईषणावेगः संभवति। अतः अवर्जनीयः निर्यपातः। अतः आत्मघातिनः जनाः संभवन्त्येव। यज्ञागाद्यनुष्ठानं भवेत् तथापि एषा एव गतिः। अतः वेगेन भगवदुपासने प्रवृत्तो भवेत्। ओके, तदग्रे यद्वा इति व्याख्यानान्तरं तदग्रिमे वर्गे आलोकयामः। जय श्री स्वामिनारायण।